ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ चतुर्थोऽध्यायः ज्ञान कर्म संन्यास योगः। श्री भगवानुवाच इमौ विवस्वते योगं प्रोक्तवानगमव्ययम् विवस्वाननवे प्राग मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेगमगता यो वो नष्टः परन्तप स एवायं मयादित्य योगप्रोक्तपुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयाम् त्वमातौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव सार्जुन तान्यगौ वेद सर्वाणि न त्वौ वेत्त परन्तप अजोऽपि सन्नव्यथात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृता धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवयो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः भगवो नानतपसा भूतवद्भावमागताः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वसः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिप्पन्ति न मे कर्मफले स्पृहा इति मायोऽभिजानाति कर्मभिर्न स भिद्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किं कर्मेदि कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षयसे शुभात् कर्मणोऽप्यपि बोधव्यं च कर्मणः अकर्मणश्च बोधव्यं गगनाकर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येष स युक्तः कृष्ण कर्म कृत तस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः नानाग्निदग्ध कर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिः प्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त सर्व परिग्रहः शारीरं केवलं कर्म
कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वादीप्तितो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य नानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन दैवं ब्रह्मकर्म समाधिना दैवमेव परायज्ञं योगिनः पर्युपासते ब्रह्माग्नो वा परे यज्ञं यज्ञेनैवोपजुह्वति सोऽस्त्रतीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रिया कर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपोयज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञश्च यतयः संशितौ व्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदः यज्ञशपितकल्मषाः यज्ञशिष्ठामृतभुजाः यान्ति ब्रह्म सनातनं नायल्लोकोऽस्य यज्ञस्य कुतोऽन्यः कुरु सत्तमम् एवं बहुविधा यज्ञाः मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयात् यज्ञात् यज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विधि प्राण प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनास्तप्तदर्शिनः यज्ञात्वा न पुनर्मोघम् एवैयास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमं सर्वं ज्ञानप्लेवनैव वृजिनं सन्ति हृष्यति यतैधांसि समिद्धाग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तस्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावा लभते नानं तत्परः संयतेन्द्रियः नानल्लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञानश्चाश्रद्धानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परः न सुखं संशयात्मनम् योगः सन्न्यस्तकर्माणं ज्ञानसंच्छिन्न संशयम् आत्मवन्तन कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं हृदस्थं ज्ञानासीनात्मना चित्वैनं संशयं योगम् आदिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु
उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पञ्चमोऽध्यायः। कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यश्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयशकरावुभौ तस्योस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो नो द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यासितः सम्यक् उभयोर्विन्दते फलम्। यत्साङ्ख्यैः प्राप्यते स्नानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। सन्न्यास यत्सन्न्यासस्तु महाभागो गमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्वजन् जिघ्रन् अश्नन् गच्छन् स्वनन् स्वचन् प्रलपन् विसृजन् गृह्णन् उंशन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्ते इति धारयन्। ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्म शुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यास्यास्ते सुखौ वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। न दते कस्यचित् पापं न चैव सुकृतौ विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यति जन्तवः। ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवच् ज्ञानं प्रकाश्यति तत्परम्। तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूत कल्मषाः। विद्या विनय संपन्ने ब्राह्मणे हविहस्तिनि क्षुणि चैव स्वपाके च पंडिता समदर्शिनः। इहैव दर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः। न प्रक्षेपन्ति
प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्म ब्रह्मवित् ब्रह्मवित् ब्रह्मणि स्थितः भाग्यस्पर्शेष्व सक्तात्मा विन्दत्यात्मनि यत् सुखम् यब्रह्मयोगयुक्तात्मा सुखमक्षमश्नुते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुद्धक शक्रोधीरैव यस्थोढुं प्राक्शरीरविमोक्षणात् कामः क्रोधोद्भवौ वेगं स युक्तः स सुखी नरक योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्म निर्वाणं ब्रह्मभूतोऽधि गच्छति लभन्ते ब्रह्म निर्वाणं मृषयः क्षीणकल्मषाः छिन्नद्वैधायदात्मानः सर्वभूत हिते रताः कामक्रोधावियुक्तानां यतिनायतचेतसाम् अभिदो ब्रह्म निर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्भाग्यान् चक्षुषैवान्त्र भ्रुवोः प्राणापानौ समौ कृत्वा नासभ्यन्तरचारिणौ यतीन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणाः विगेदच्छा भयक्रोधाः यः सदा मुक्त एव सः मुक्तारयज्ञतपसां सर्वलोकमहेश्वरं सुकृतं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सन्न्यासयोगो नाम पञ्चमोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः। श्री भगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निर्नचाक्रियः यं सन्न्यासमिति प्राहुः योगन्तो विद्धि पाण्डव न ह्यसन्न्याससङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शुभः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुजश्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्थ तोच्यते उद्धरेतात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना चितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रसादस्य परमात्मा समाहितः शीतोष्णसुख दुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यतो योगी समलोष्टाश्म काञ्चनः शीघ्रन्मित्रार्युदासीन मध्यस्थत् वेश्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते
योगी युञ्जीत सततम् आत्मानं रजसि स्थितः एकाकियत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्चरितन्नातिनीचं शैलाजिनः कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यदचित्तेन्द्रियक्रियक उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये समङ्काय शिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभीः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यस्तु योगोऽस्ति न चैकान्तमनस्तः न चाति स्वप्नशीलस्य जागृतो नैव सार्जुन युक्तहारविकारस्य युक्तश्रेष्ठस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखदा यदा विनियतञ्चित्तम् आत्मन्येव तिष्ठते निःस्पृहः सर्वकामेभ्यः युच्यते तथा यदा दीपो निवातस्तः नेङ्गते सोपमा स्मृता योगिनो यदचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुधै योगसेवया यत्र चैवात्मनात्मानं पश्यत्नात्मनि तुष्यति सुखमात्यन्तिकै यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यल्लब्ध्वा चापरल्लाभं मन्यते नाधिकन्ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तौ विद्या दुःख संयोग वियोग योग संहितं सनिश्चयेन योगतव्यः योग निर्वन्न चेतसा संकल्प प्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनैस्वेन्द्रियग्रामं विनियम्य समन्ततः शयनसैनरुपरमेत् बुद्ध्या तृतीग्रहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनसञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशन्नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शिनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्यागन्न न प्रणश्यामि न च मे न प्रणश्यति सर्वभूतस्थितियो मां भजतीत्कत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते
आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः यो योगस्त्व अर्जुन उवाच यो योगस्त्वया प्रोक्तः साम्येन मधुसूदन येत्स्यागन्न पश्यामि सञ्जलत्वास्ति स्थितं स्थिराम् संचलं हि मनः कृष्ण प्रमादि बलवदृढं तस्यागन्निग्रहं मन्ये वायोरिव सुदुष्कृतं श्रीभगवानुवाच असंशयं महाभागो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असह्यतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता वाप्युतुमुपायतः अर्जुन उवाच अयदि श्रद्धयोपेतः योगश्चलितमानसः अप्राप्य योगसंसिद्धिं काङ्गदिं कृष्ण गच्छति कच्छिन्नो भय विभ्रष्टः छिन्नाभिमिव नश्यति अप्रदिष्टो महाबाहो विमूढो ब्रह्मणः एतन्मे सयशं कृष्ण छेतुमर्गस्य शेषतः स्वतन्त्य संशयत्यास्य चेता न ख्युपपद्यते श्रीभगवानुवाच पार्थ नैवेगनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कच्चित् दुर्गतिं तात गच्छति प्राप्त पुण्यकृता लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमदाङ्केकं योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव क्रियते वशोऽपि च जिज्ञासुरपि योगस्य शब्दब्रह्मादिवर्तते प्रयत्नात्यतमानस्तु योगी संशुद्ध किल्पिषग अनेकजन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मदोऽधिकः कर्मभ्यसाधिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः।